रकाररहिता जै पीमनायकव चल परियुगे श्री स्वामी समरवतार दारकबाइमा परम सुखरम् केवला द्वन्द्वादितं गनसदृशां तमशाम् एकं नित्यं विमलाचलम् सर्वदी काक्षि भूतम् त्रिगुणरहित सद्गुरु त्वं नमामि गुरुर् ब्रह्मा गुरुर् विष्णु गुरुर् देवो महेश्वरा गुरुर् पवित्रं धर्मं स्नानान्ते श्री सद्गुरु स्वामी समर्थ मा देवता व्यो नमः कृतस्नानं समर्पयामि स्नानान्तरेण शुद्धो सकल पूजाते सर्व उपचरते नन्दपुष्पं समर्पयामि शेष उपचरते प्रार्थना पूर्वं नमस्कारं करोमि ओ नित्यं त्वं ब्रह्मा सं विष्णो सं रुद्रा समिद्रा त्वमग्नेश्यासं चन्द्रमासं ब्रह्मपुर्वसुरं धनादि पूर्वमुच्य रमणादि तदनन्दरम् अनुस्वार परचरार्वारेण अजोद एतत्वमन स्वरूपम गकार परवारोपां आकारो मध्यम रोपां अनुस्वार संतरोपां बिन्दो रोदरोपां राद संधारण चैता संधि चैशा गणेश विद्या गणदर्शन च उद्गायत्री चंदा गणपति देवा ॐ न नमः एकदन्ताय वित्महे वक्रतुण्डाय धीमहि

जय ब्रह्मचर्य महापापा जय ब्रह्मचर्य स सर्वति स सर्वति स एवं वेद च ॐ भद्रं कर्णे विष्मयाम देव भद्रं भक्षमाश्राश्रे रङ्गे सुवासुरभूमिव इतव्यधाय ॐ स्वसि न इन्द्र वृद्र स्वसि न पोषा विश्वभेदाः स्वसि न तारसु अर्षने मे स्वसि न बृहस्पतिर्ददार्चो शराबत शरा गुण तो सभी व्यवहे तेजस्वी नवे तवसुम विदा वह ओम शांति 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 बना वागृवा रमेन्द्र ते विष्णयता पदम् ओ सहसा व्या मनस दे सूर्यस्य वर्चस्व इन्द्रस्य इन्द्राणि वेशया मे बलाय श्री ओ शान्ति oh, शान्ति शान्ति पुरं करुणावतारं संसारसारं भुजनेन्द्रहारं सदा वसन्ति रुजया सद्गुरु स्वामी समर्थमारा देवताभ्यो नमः कर्पूरनिराजनं सङ्गरशयामि ओ सद्गुरु स्वामी समर्थमारा देवताभ्यो नमः प्रार्थना नमस्कारं करोमि हरि ओं तत्स हरिः ओं तत्स हरि ओम् तत्स